आचार्यमतपाठोदौ बालानपि निनीक्षतां भीमतां कोऽपि गोपाल पोत पोत इवास्तुना। सर्वेभ्यः नमो नमः। शब्द परिच्छेदस्य आरम्भादेव अस्ति विषयः। अनुमानतः परस्ताद् उपमानं वर्णयन्ति तर्कविदः वादिपरिग्रहभूम्ना वयं तु शाब्दं पुरस्कुर्मः। सामान्यतः अन्यत्र ग्रन्थेषु प्रत्यक्षप्रमाणम् अनुमानप्रमाणम् अनन्तरम् उपमानप्रमाणोत्तरं शब्दप्रमाणस्य निरूपणं दृष्टम्। अत्र ग्रन्थे तु अनुमानोत्तरं साक्षात् शब्दप्रमाणस्य निरूपणं पश्चादुपमानप्रमाणस्य निरूपणम् इति किमर्थम् इत्यस्याः शङ्कायाः कृते इदमस्ति। वादिपरिग्रहभूम्ना वयं तु शाब्दं पुरस्कुर्मः। आस्तिकदर्शनेषु वैशेषिकदर्शनं विहाय सर्वैः शब्दप्रमाणम् अतिरिक्तप्रमाणत्वेन स्वीक्रियते। अतः बहुभिः वादिभिः अस्य ग्रहणात् अस्य आदरः अतिरिक्तप्रमाणत्वेन आदरो वर्तते इति कृत्वा विशिष्य मीमांसादर्शने च शब्दप्रमाणस्यैव अधिकतरम् उपयोगः अस्ति इति कृत्वा अपि च आग्रहवशात् शब्दप्रमाणस्य उपमानात् आदौ निरूपणं तदेव प्रतिज्ञातम् अस्मिन् ग्रन्थे आदौ। वादिपरिग्रहभूम्ना वयं तु शाब्दं पुरस्कुर्मः शब्दप्रमाणम् आदौ वदामः इत्यर्थः। अग्रिमपङ्क्तौ अग्रिमश्लोके तस्य स्वरूपं समग्रमपि अत्रैव सङ्गृहीतमस्ति। तत्र तावत् पदैर्ज्ञातैः पदार्थस्मरणे कृते असन्निकृष्टवाक्यार्थज्ञानं शाब्दमितीर्यते। एतादृशं ज्ञानं शाब्दज्ञानं भवति। तस्य साधनं व्यापारादिकं च अत्रैव सङ्केतेन निर्दिष्टम्। तत्र तावत् प्रथमतः किं पदैः ज्ञातैः ज्ञातैः पदैः पदार्थस्मरणम् इदं सर्वमपि प्रसिद्धं वर्तते। स एव क्रमः अत्रापि अस्ति शाब्दबोधस्य। आदौ वाक्यश्रवणं पश्चात् पदार्थोपस्थितिः पश्चात् अन्वयबोधः। अत्रापि सैव स्थितिः, परन्तु ज्ञातैः पदैः इति विशिष्य उल्लिखितमस्ति। एवञ्च पदैर्ज्ञातैः पदार्थस्मरणे कृते पश्चात् असन्निकृष्टवाक्यार्थज्ञानं, कीदृशं वाक्यार्थज्ञानम् अत्र शब्दप्रमात्रत्वेन अपेक्षितम् इत्यस्य कथनार्थमेव असन्निकृष्ट इति पदयोजना कृता। अग्रे असन्निकृष्टपदस्य अनधिगत अबाधितार्थविषयकप्रमा इत्यस्मिन्नर्थे वाक्यार्थप्रमा इत्यस्मिन्नर्थे पर्यवसानं सूचितम्। अतः तादृशं यद् वाक्यार्थज्ञानं तदेव शाब्दम् इति ईर्यते उच्यते इत्यर्थः। सामान्यतः स्वरूपम् उक्त्वा इदानीं विवरणं प्रस्तूयते अग्रे। तदिदं शाब्दज्ञानं व्युत्पत्त्यधीनम् इति तत्प्रकारम् आदौ प्रदर्शयामः। शाब्दस्य वाक्यार्थस्य अन्वयस्य ज्ञानं यत् शब्दात् जायमानम् इदं ज्ञानं व्युत्पत्त्यधीनम्। व्युत्पत्त्यधीनम् इत्यनेन शक्तिग्रहाधीनम् इत्यत्र तात्पर्यमस्ति। तर्हि शक्तिग्रहः आदौ अपेक्षते, तदुत्तरमेव श्रुतैः पदैः पदज्ञानोत्तरं पदार्थस्मरणद्वारा वाक्यार्थबोधः भवति। अतः प्रथमतः शक्तिग्रहप्रकारः प्रदर्श्यते। शक्तिग्रहसहकृतेनैव पदार्थज्ञानेन पदाज्जायमानेन शाब्दबोधः भवति। अतः शक्तिग्रहस्य आदौ निरूपणीयत्वं, सः कथं भवति इति तत्प्रकारम् आदौ प्रदर्शयामः इत्यनेन उच्यते। प्रसिद्धा एव प्रक्रिया विद्यते। प्रयोज्यप्रयोजकवृद्धयोः व्यवहारं दृष्ट्वा बालः विद्वित्सुः यदा पदपदार्थसम्बन्धम् अवधारयति सैव प्रक्रिया अत्रापि सर्वत्र या प्रसिद्धा सैव वर्णिता अस्ति। बालो हि गाम आनय पुत्रस्ते जातः इत्यादि वाक्यानन्तरं प्रवृत्तिं हर्षादिकं वा कस्यचित् उपलभ्य तयोः बुद्धिपूर्वकत्वात्
गवानयन पुत्रजननादि अर्थबुद्ध्यन्तरमेव अनन्तरम् एव अस्य प्रवृत्तिहर्षादिकं जातम् इति बुध्यमानः कथमस्ति। प्रथमतः एकः उत्तमवृद्धः प्रयोजकवृद्धः, अपरः मध्यमवृद्धः प्रयोज्यवृद्धः, तयोः संवादं शृण्वन् अयं बालः शक्तिग्रहं सम्पादयति। प्रक्रिया कथमस्ति, वाक्यद्वयम् उदाहृतमत्र। गाम् आनय इत्येकं, पुत्रस्ते जातः। सूक्ष्मदृष्ट्या पश्यामश्चेत् पुत्रस्ते जातः इति सिद्धवाक्येऽपि शक्तिग्रहः भवति, शाब्दबोधो भवति इत्यादि प्रदर्शनार्थं कृतं वर्तते। गाम् आनय इति वाक्यमादाय विस्तरेण विचारः अस्ति। गाम् आनय पुत्रस्ते जातः इत्यादि वाक्यानन्तरम्, एतादृशवाक्यानन्तरं नाम वाक्यश्रवणोत्तरम्, किं पश्यति? प्रवृत्तिं हर्षादिकं वा कस्यचित् उपलभ्य। अयं बालः श्रोतुः प्रवृत्तिं पश्यति अथवा श्रोतुः हर्षादिकं वा पश्यति। तत्र श्रोतुः प्रवृत्तिः या वर्तते तादृशप्रवृत्त्युत्तरमेव अस्य तयोः बुद्धिपूर्वकत्वात्, तयोः प्रवृत्तिहर्षयोः बुद्धिपूर्वकत्वादिति तादृशज्ञानपूर्वकत्वात् इत्यर्थः। प्रवृत्तिः इदानीं शास्त्रे यः प्रसिद्धः क्रमः वर्तते, ज्ञानम् इच्छाकृतिः इति, तेनैव क्रमेण अत्रापि वाक्यार्थविवरणं प्रकाराः अस्माभिः ज्ञायन्ते प्रायः। तत्र इयं प्रवृत्तिः या वर्तते सा प्रवृत्तिः ज्ञानजन्या अस्ति। प्रथमतः क्रियां आधारीकृत्य अनुमानं करोति। इयं या क्रिया वर्तते सा क्रिया या अस्ति सा ज्ञानजन्या, एवं ज्ञानं शब्दबोधोत्तरं जायमानं, शब्दश्रवणोत्तरं जायमानमिति अन्वयव्यतिरेकेण अस्य तथा ग्रहो भवति। गवानयन पुत्रजननादि अर्थबुद्धि अनन्तरम् एव, गवानयन विषयकं ज्ञानमेव गवानयने प्रवृत्तिजनकं भवितुमर्हति। एवमेव पुत्रजननादि यः अर्थः, तादृश अर्थबोधोत्तरमेव तद्वशात् हर्षः भवितुमर्हति। अतः तादृशबुद्ध्यनन्तरम् एव अस्य प्रवृत्तिहर्षादिकं जातम् इति बुध्यमानः, एवं सः बालः सर्वं चिन्तयन् वर्तते। तादृश अर्थबुद्धेश्च शब्दानन्तरमेव जातत्वात् गवानयन विषयक हर्षविषयक पुत्रजनन विषयक बुद्धिः कदा जाता? बुद्धि शब्दानन्तरम् एव जाता। शब्दानन्तरं नाम वाक्य उच्चारणात् उच्चारणोत्तरं वाक्यश्रवणोत्तरमेव जाता, तदुत्तरमेव प्रवृत्त्यादिकं जातं नियमवशात्। तर्हि शब्दानन्तरमेव जातत्वात् तादृशान्वयव्यतिरेकोऽपि अत्र दृश्यते। अतः गाम् आनय इत्यादि शब्दस्य गवानयनादि अर्थबोधकत्वम् अवबुध्यते। गाम् आनय इत्यादि शब्दस्य इत्यत्र शब्दपदेन न शब्दः ग्राह्यः, अपि तु समग्रं वाक्यं। गाम् आनय इति एकं वाक्यमस्ति इदानीं। तर्हि एतादृशवाक्यस्यैव इदानीं शक्तिग्रहः प्रथमतः जायते। गाम् आनय इत्यादि शब्दस्य गवानयनादि अर्थबोधकत्वम्, एतादृशः समग्रः पिण्डितः शब्दः वाक्यरूपः, एतादृशगवानयनरूपस्य अर्थस्य बोधकः इति प्रथमतः अवगम्यते। तदा च पिण्डितः एव शब्दः पिण्डितस्य एव अर्थस्य बोधकतया ज्ञातः। तदा नाम प्राथमिकव्युत्पत्तिकाले यदा गाम् आनय पुत्रस्ते जातः इत्यादि वाक्यश्रवणं कृतं, प्रवृत्तिहर्षादिकं च उपलब्धं, तदुत्तरं पिण्डितः गाम् आनय इति, गाम् इति गौः इति एकं पृथक् पदं वर्तते, आनय इति एकं पृथक् पदं वर्तते इत्यादि अज्ञानावस्थायाम् इदं जातमस्ति। समग्रस्य पिण्डितस्यैव शब्दस्य पिण्डितः गवानयन विषयकः अर्थः वर्तते इति प्राथमिकी बुद्धिः जायते। पिण्डितस्यैव अर्थस्य बोधकतया ज्ञातः अनेन बाले। पश्चात् किं भवति? सापि प्रक्रिया अस्माभिः प्रायः ज्ञायते, तदेव अत्र वर्ण्यते। ततश्च गाम्बधान अश्वम् आनय इत्यादि प्रयोगान्तरेषु
अन्यान्यपि प्रयोग अन्येष्वपि प्रयोगेषु इदानीं तस्य अवधानं भवति किं भवति तत्र इत्यादि प्रयोगांतरेषु पदांतर योग त्याग रूप आवापोद्वापौ दृष्ट्वा गो शब्दः सास्नादिमतो वाचकः आनय शब्दः आनयन क्रियावाचकः इत्यादौ पदार्थ विवेकम् अवधारयति वाक्यांतर श्रवणोत्तरम् इदं ज्ञायते पूर्वं गाम आनयेति वाक्यं श्रुतं इदानीं गाम बधानयेति वाक्यं श्रूयते गाम बधानयेति वाक्ये गोपदं पूर्ववदेव वर्तते गाम इति परन्तु आनय पदस्य अत्र त्यागो जातः तस्य त्यागः नाम तस्य उद्वापः जातः एवं आनय इत्यस्य स्थाने बधानयेति पदस्य आवापश्च जातः तर्हि अस्मिन् वाक्ये आवापोद्वापौ दृष्ट्वा एवमेव अन्यदपि वाक्यं शृणोति यत्र अश्वमानय इत्यादृशवाक्ये आनय इति पदं तथैव वर्तते परन्तु अश्वपदस्य आवापः जातः गोपदस्य च उद्वापः जातः वर्तते तर्हि एतादृश उभयत्र अनेकेषु वाक्येषु उदाहरणतया इदं स्वीकृतमस्ति अनेकेषु वाक्येषु किं भवति आवापोद्वापः दृश्यते किं भवति अनेन आवापोद्वापेन इत्युक्तौ क्रिया तु सैव क्रियमाणा दृश्यते परन्तु कर्मीभूतः पदार्थः आनयनस्य अन्यः वर्तते एवमेव या गौः पूर्वम् आनीता आसीत् इदानीं तत्र क्रियान्तरं जायमानं वर्तते तर्हि एतादृश विविधान् अर्थान् पश्चात् यदा पश्यति तदा पदार्थविवेकः तस्य भवति गाम् आनयेति समग्रं पदं गोकर्मक आनयनस्य वाचकमिति तेन पूर्वम् अवधारितम् इदानीं तु गौपदस्य तावदर्थः अयं प्राणिविशेषः सास्नादिमान् वर्तते आनयन क्रिया तु एतस्मात् भिन्ना काचन वर्तते अतः अत्र गामानयेति न समग्रं पदं वाचकं नाम इदं वाक्यं वाचकं नास्ति परन्तु गोपदम् एतादृशस्य सास्नादिमतः पदार्थस्य वाचकम् एवम् आनयन पदं च एतादृशक्रियायाः वाचकमिति विवेकः पदार्थविवेकः तस्मात् पदविवेकः वाचकपदविवेकः तस्य सञ्जायते इदानीं तु प्रसिद्धशक्ति शक्तिग्रह या अस्माभिः व्यवह्रियते सः अस्य सञ्जातः ततश्च गाम्बधान अश्वम् आनय इत्यादि प्रयोगान्तरेषु पदान्तरयोग त्यागरूप आवापोद्वापौ दृष्ट्वा गोशब्दः सास्नादिमतो वाचकः आनयशब्दः आनयन क्रियावाचकः एवं क्रियाकारकभेदमपि अवगच्छति सम्यक् क्रियावाचकः शब्दः बधान इति शब्दः पुनः तेन दृष्टः सः पुनः अन्यस्मिन् वाक्ये अन्यकर्मकः दृष्टः एवं बधानक्रियायाः वाचकः सः भवति इति क्रमेण न एकस्मिन्नेव दिने क्रमेण गच्छता कालेन तस्य एतादृश तत्तत् पदविषयक पदार्थविषयकविवेकाः सम्पद्यन्ते आनयनक्रियावाचकः इत्यादौ पदार्थविवेकम् अवधारयति एतावता पदपदार्थसम्बन्धः यः व्युत्पत्तिरूपः यं विना शाब्दबोधस्य अनिर्वाहः तस्य प्रकारः प्रदर्शितः एवञ्च वाक्यश्रवणोत्तरं वाक्यार्थबोधस्य मध्ये या पदार्थोपस्थितिः जायते तस्याः कृते आवश्यकं शक्तिज्ञानम् इदानीं सम्पादितम् इत ऊर्ध्वं कथं प्रक्रिया वर्तते इतः परं तस्य चिन्तनम् तत्रापि पदश्रवणोत्तरं पदार्थस्मरणमिति अस्माभिः सामान्यतः व्यवह्रियते पदार्थस्य स्मरणं जातं स्मरणात्मकं ज्ञानं जातं वा अन्यादृशं ज्ञानं जातमिति विषयः अग्रिमपङ्क्तौ स्पष्टीक्रियते तच्च पदैः पदार्थबोधनं शब्दशक्तिजन्यत्वात् अभिधानम् एव इति पार्थसारथिप्रभृतयः तेषां मतं वर्तते पार्थसारथिमिश्राणां मतं पदश्रवणोत्तरं पदार्थविषयकं यद् ज्ञानं जायते तत् पदार्थविषयकं ज्ञानं सामान्यतः अस्माभिः वर्ण्यते एकसम्बन्धिज्ञानम् अपरसम्बन्धिस्मारकम् इति धिया अथवा शक्तिज्ञानवशात् अयं शब्दः अस्मात् शब्दात् अयमर्थो बोद्धव्यः इति सङ्केतवशात्
पदश्रवणो संकेतवशादपि पदस्मरणोत्तरम् पदश्रवणोत्तरम् तत्संबंधिनः अर्थस्य स्मरणं भवति एवञ्च स्मरणात्मकं तत् ज्ञानं सर्वत्र इदमेव प्रायः स्वीक्रियते। पार्थसारथि मिश्राः वदन्ति तादृशं ज्ञानं न जायते अपि तु अभिधानरूपं स्मृतिभिन्नमेकम् अनुभवात्मकं ज्ञानं वर्तते। पदे एव तस्य व्यापारः दृष्टः। पदश्रवणोत्तरं यत् पदार्थज्ञानं जातं तत् पदार्थज्ञानं स्मृत्यात्मकं न अपि तु अभिधानात्मकम्। अभिधानात्मकमित्यस्य कथं स्वरूपः स्वरूपं ज्ञातव्यम् इत्युक्तौ पदा पदश्रवणोत्तरं यत् पदार्थस्य ज्ञानं जायते तत् ज्ञानम् एकः अनुभवः अस्ति न तु स्मरणम्। तर्हि तस्य अनुभवस्य किं कः प्रकारः इत्युक्तौ अभिधानम् एव तत् शब्दे शब्दस्थले सर्वत्र एवं दृष्टं वर्तते। शब्दश्रवणोत्तरं तदर्थस्य यद् ज्ञानं जायते तद् ज्ञानम् अभिधानात्मकज्ञानं न तु स्मरणम्। अन्ये तु आचार्याः अग्रे उक्तमस्ति शब्दोऽपि संस्कारोद्बोधनद्वारेणैव पदार्थं बोधयति इति स्मरणमेव पदार्थज्ञानम् इति चिदानन्दादयः। अन्ये सर्वेपि पूर्वोक्तरीत्यैव संस्कारोद्बोधः पूर्वं पदपदार्थसम्बन्धः यदा गृह्यते तदा तादृश अनुभवेन यः संस्कारः अधीयते तादृशसंस्कारस्य पदश्रवणोत्तरम् उद्बोधः जायते उद्बुद्धसंस्कारः पदार्थस्य स्मरणं जनयति। तर्हि स्मरणात्मकमेव इदं पदार्थम् अवान्तरव्यापारो यः कथ्यते तेन च अग्रे पदार्थस्मरण अन्वयबोधः जायते। इतः परम् अन्या एव चर्चा वर्तते। एतादृशमतद्वयमत्र स्थापितम्। इतः परं कः विषयः इत्युक्तौ अयं यः वाक्यार्थबोधः जायमानः वाक्यश्रवणोत्तरं तस्य जनकं किम्। प्रायः अस्माभिः ग्रन्थान्तरे न्यायादिग्रन्थे इदं ज्ञातं वर्तते यत् पदज्ञानं तु करणं द्वारं तत्र पदार्थतिः शाब्दबोधफलं तत्र शक्तिः सहकारिणि। तत्र पदज्ञानमेव करणं शाब्दबोधस्य वाक्यार्थज्ञानस्य जनकत्वेन स्वीकृतं वर्तते। पदज्ञानम् अवान्तरव्यापारश्च भवति पदार्थस्मरणरूपः। अत्र कश्चन तत्र विशेषः वर्तते इति कृत्वा अस्य उपक्रमः कृतः तैः। तथा च पदानां प्रत्येकम् अर्थेषु नियमितानाम् अपि प्रत्येकम् अर्थेषु नियमितानाम् इत्युक्तौ पूर्वं यः पदार्थविवेकः अवधारितः तद्वशात् गोपदम् एतादृश गोत्ववाचकमेव एवम् आनयनपदं क्रियायाः वाचकम् इत्यादि विवेकः प्रकृतिप्रत्ययविभागेनापि सञ्जातः वर्तते। तावत्पर्यन्तं तु सम्यक्। यद्यपि एवं नियमितानाम् अपि आदितः प्रभृतिपरिदिष्टम् एकविशिष्टार्थज्ञानतात्पर्यं तावत् अवतिष्ठते। एतावता पदार्थविवेकः यद्यपि जातः अस्ति परन्तु सर्वत्र वाक्यप्रयोगे इदमेव दृष्टं यत् एकः कश्चन विशिष्टार्थः एतैः सर्वैः पदैः सम्भूय एकः कश्चन विशिष्टः अर्थः अखण्डः बोध्यते। तर्हि किं ज्ञायते एतावत्पर्यन्तं पदानाम् एकविशिष्टार्थबोधतात्पर्यकत्वं नाम केवलपदार्थस्मरणाय एतेषां पदानां व्यापारः नास्ति अपि तु तदुत्तरं सर्वेषाम् अर्थानां यः सम्बन्धः ज्ञायते सः एव सम्बन्धः तादृशसम्बन्धज्ञानम् अन्वयज्ञानम् अथवा वाक्यार्थज्ञानमेव अत्र एतेषां पदानां प्रयोजनमस्ति इति तात्पर्यम् अवध्रियते। तदुत्तरं किं भवति एवं पदार्थज्ञाने स्थिते पदार्थज्ञानं विविच्चयज्जातं तत् स्मरणात्मकं वा भवतु अभिधानात्मकं वा भवतु तत्तु जायते। पदार्थज्ञाने स्थिते यत् पुनः तदनन्तरं पदार्थज्ञानोत्तरं पदार्थस्मरणोत्तरम् एकविशिष्टार्थज्ञानरूपं वाक्यार्थज्ञानं जायते तत् पदैरेव वा पदार्थस्मृतिभिर्वा जन्यते इति चिन्तायां। विषयः कः अत्र
पदैहि तत् वाक्यार्थ ज्ञानं जायते वा पदं तत्र करणं वा उत पदार्थाः मीमांसा मतं तु पदार्थाः अत्र न्यायमतं प्रथमतः उपन्यस्तं तु पदमेव पदान्येव तत्र पदार्थ स्मरण रूप व्यापार द्वारा शब्द बोधं जनयति। तर्हि प्रथमतः पदार्थ स्मृति भिर्वा जन्यते इति चिन्तायां पदानां अत्र अग्रे इत्ययं तावत् तार्किक साधारण पक्षः इत्यत्र कश्चन पुंतौ दोषः जातः अस्ति, कश्चन ग्रन्थः त्रुटितः वर्तते इति गुरुचरणैः सूचितम्। अतः इदमस्माभिः अत्र बुद्धौ स्थापयित्वा एव अग्रे गम्यतां यत् पदज्ञानमेव करणम् अस्ति इति न्यायसाधारणपक्षः। पदार्थज्ञानम् अवान्तरव्यापारः अथवा पदार्थज्ञानं मध्ये भवति, सः व्यापारः अस्ति न वा इत्यादि अन्यः चर्चाविषयः, परन्तु पदार्थज्ञानं मध्ये भवति। पदश्रवणोत्तरमेव शक्तिज्ञानसहकारेणैव शाब्दबोधः जायते, एतावत्पर्यन्तं न्यायसाधारण्यं वर्तते विषये। करणविषये एव काचन चिन्ता अस्ति, अतः तस्य उपस्थापनं न्यायमतेन एवं कृत्वा पश्चात् तस्य प्रत्याख्यानार्थम् इयं पंक्तिः अग्रिमा वर्तते। पदानां पदार्थबोधोपक्षीणत्वात् व्यवहितत्वाच्च पदार्थाः एव स्वसंसर्गरूपं वाक्यार्थं बोधयन्ति। एतावत्पर्यन्तं पदानामित्यारभ्य बोधयन्ति इत्यपर्यन्तं ग्रन्थः समीचीनः। इत्येन तावत् तार्किकादि साधारणपक्षः इति ग्रन्थः अत्र न युज्यते, यतोहि अग्रे वयं तु पदार्थाः लक्षणया एव वाक्यार्थं बोधयन्ति इति ब्रूमः इति वर्तते। तर्हि पूर्वः पक्षः कश्चन भवति चेदेव वयं तु ब्रूमः इति कृत्वा सिद्धान्तः भवति, अतः अग्रिमः ग्रन्थः अनेन सङ्गतः अस्ति। इत्ययं तावत् तार्किकसाधारणपक्षः इति कस्य अर्थस्य कृते युज्यते इत्युक्तौ शक्तिज्ञानपूर्वकं पदार्थश्रवण पदश्रवणोत्तरं वाक्यश्रवणोत्तरं पदार्थस्मृतिः ज्ञानं पदार्थज्ञानं तदुत्तरं वाक्यार्थबोध इति समाना प्रक्रिया। पदानां किमर्थं करणत्वं न इत्यस्य कृते उच्यते, पदानां पदार्थबोधोपक्षीणत्वात् एकं कार्यं तैः कृतं, पदार्थोपस्थितिः जनिता, तावतैव तेषां व्यापारविरमः तत्र स्वीकर्तव्यः। एतेषाम् एकं मुख्यं कार्यं सञ्जातं, पदानां पदार्थस्मृतिः। अतः तस्य पुनः वाक्यार्थजनकत्वं न अङ्गीकि वाक्यार्थज्ञानजनकत्वं न अङ्गीकर्तव्यम्। अन्यच्च किं वर्तते, व्यवहितत्वाच्च व्यवधानमपि वर्तते पदार्थेन पदार्थबोधेन। तर्हि पदार्थबोधरूपव्यवधानवशादपि साक्षात् पदानां वाक्यार्थज्ञानजनकत्वं मास्तु, अपि तु पदार्थानामेव पदार्थसंसर्गज्ञानजनकत्वं भवति। अतः उच्यते पदार्थाः एव स्वसंसर्गरूपं, पदार्थाः इदानीं ये उपस्थिताः सन्ति ते स्वसंसर्गरूपं, स्वपदेन पदार्थं गृहीत्वा तेषां यः संसर्गः क्रियाकारकसंसर्गः अन्यः अस्माभिः यः वाक्यार्थो नाम एतादृश एव भवति, तर्हि सः संसर्गः तद्यद् वाक्यार्थज्ञानं वर्तते तत् ज्ञातैः पदार्थैः इदानीम् उपस्थितैः पदार्थैरेव जायते। स्वसंसर्गरूपं वाक्यार्थं बोधयन्ति इदं वर्तते एतादृशं। तदेव अग्रे पुनः तैः विशिष्य कथम् अस्य प्रक्रिया कथं स्वीक्रियता, पदार्थाः कथं वाक्यार्थबोधस्य कारणीभूताः भवन्ति इति अग्रे प्रतिपाद्यते। वयं तु पदार्थाः एव पदार्थाः लक्षणया एव वाक्यार्थं बोधयन्ति इति ब्रूमः। सामान्यतः संसर्गमर्यादया वाक्यार्थबोधः इति उच्यते, तत्र पदैः पदार्थस्मरणे कृते तेषाम् उपस्थितानां पदार्थानां तस्मिन् वाक्ये सम्भूय वाक्येन नाम पदैः उपस्थापितत्वात् ते सर्वेपि उपस्थिताः पदार्थाः तत्र खलेकपोतन्यायेन परस्परम् अन्वयं प्राप्नुवन्ति। स च अन्वयः यः परस्परं क्रियाकारकयोः सञ्जातः ज्ञातः वर्तते, सः अन्वयः कथम् उपस्थितः तादृशसम्बन्धस्य ज्ञानम् इत्युक्तौ यस्मादत्र ते सर्वेपि उपस्थिताः सन्ति, तस्मात् संसर्गमर्यादया तेषां योग्यत्वमपि वर्तते, आसक्तिः वर्तते, आकाङ्क्षादिकं सर्वं वर्तते, अतः
पुनः संसर्गांशे शक्तिः अथवा संसर्गांशे पदस्य पदार्थस्य वा न कोऽपि व्यापारः अपेक्षते अपि तु सः अवबुध्यते वाक्यार्थज्ञानतया इति सामान्यतः स्वीकृतम्। अत्र तु तत्र लक्षणा स्वीक्रियते शाब्दत्वसिद्ध्यर्थं पदव्यापारः अपेक्षते अन्यथा सः शाब्दबोधो न स्यात्, अतः पदार्थानां व्यापारः अवश्यं तत्र स्वीकर्तव्यः कश्चन लक्षणारूपः संसर्गेन संसर्गबोधेन सह, अतः अत्र लक्षणा अङ्गीक्रियते मध्ये, परन्तु सा न पदानाम् अपि तु पदार्थलक्षणवत्। वयं तु पदार्थाः लक्षणया एव वाक्यार्थं बोधयन्ति इति ब्रूमः। इदानीं लक्षणा किमर्थं कथञ्च, किमर्थम् इति अस्माभिर्ज्ञातं, कथं कुतः बीजं किं लक्षणायाः तद् व्युत्पाद्यते अग्रे। वाच्यार्थानुपपत्त्या हि लक्षणा भवति, प्रायः इयमेव स्थितिः गङ्गायां घोषः इत्यत्र यः वाच्यो अर्थः प्रवाहः तस्य सम्बन्धः अनुपपन्नो भवति, अतः तत्र पदा अर्थान्तरः अर्थान्तरं स्वीक्रियते तस्य इति तत्र दृष्टं। वाच्यार्थानुपपत्त्या हि लक्षणा भवति, अत्र च पदैः स्मार्यमाणाः गवादिपदार्थाः, अत्र पदश्रवणोत्तरं यदा पदार्थोपस्थितिः का गतिः, इदानीं पूर्वं दृष्टम् अस्माभिः पदार्थविवेकस्सञ्जातः, अतः ते पृथक् पृथक् एकैकः एव पदार्थः अत्र स्मर्यते तत्तत्पदेन। गवादिपदार्थाः स्मृताः, तेषां यदि अन्योन्यान्वयं यदि अन्योन्यान्वयं विना सामान्यरूपाः एव अवतिष्ठेरन् तर्हि पदानां व्युत्पत्तिसमयावधृतम् एकविशिष्टार्थबोधतात्पर्यं विरुध्येत इति विरुध्येत। एतत् परम् अग्रे अन्यो विषयः अस्य सम्बन्धि। प्रथमतः अत्र अन्यः एकः विशेषांशः कः ज्ञातव्यः इत्युक्तौ, सामान्यविशेषभावः अत्र अर्थानां मध्ये अङ्गीकृतः। एको यः शब्दार्थः आनेन क्रिया वा भवतु गौः वा भवतु, अस्य केवलस्य स्मृतस्य पदद्वारा पदार्थस्मरणव्यापारेण केवलस्य पदार्थस्य सामान्यरूपत्वम्। वाक्यार्थः कीदृशो भवति, वाक्यार्थे केवलं गौः वा केवलम् आनयनं न प्रतीयते, अपि तु गोकर्मकम् आनयनं प्रतीयते, गौश्च आनीयमाना प्रतीयते, तर्हि सः भवति अस्य सामान्यस्य विशेषः। सम्बन्धयुक्तः पदान्तर पदार्थान्तरसम्बन्धी च भवति, तस्मात् सः किञ्चित् किञ्चित् विशिष्यते अस्मात् सामान्य। तर्हि सः सामान्यबोधः वर्तते यः सर्वत्र पदोत्तरं पदश्रवणोत्तरं जायमान एवं विशेष पदार्थस्मरणं सामान्यतया, वाक्यार्थबोधः विशेषरूपः। तर्हि अयं यः वाक्यार्थबोधः सः विशेषः, निर्विशेषं न सामान्यमिति न्यायेन। यदि केवलमत्र वाक्यस्य उच्चारणं पदार्थावबोधाय कृतं स्यात् तर्हि शक्तिग्रहकाले यद् दृष्टमासीत् गाम् आनये इत्यादिस्थले, पश्चात् सर्वत्र वाक्यव्यवहारस्थले यद् एकविशिष्टार्थतात्पर्यबोधः तेषां वर्तते, जनकत्वं तत्र तात्पर्यं तत्र गृहीतं विशिष्टार्थबोधे पदानां व्यापारः, तर्हि तत् न उपपद्यते। एवञ्च अयं यः वाच्यार्थः स्मरणेन अत्र उपस्थितः सः अनुपपन्नो भवति। कि कः अनुपपन्नांशः तत्र इत्युक्तौ, विशिष्टार्थे पर्यवसानं तत्र नास्ति, केवलं स्मरणमेव यदि पदार्थस्य सामान्यरूपस्य एकस्य स्मरणं स्वीक्रियते। एतादृशवाच्यस्य अनुपपत्त्या लक्षणायाः बीजं लब्धम्, अतः लक्षणा वक्तव्या। कस्य लक्षणा? पदार्थाः वाक्यार्थं लक्षे अनुपपन्नमानाः एते पदार्थाः सामान्यरूपतया स्वविशेषं वाक्यार्थं लक्षणया बोधयन्ति, तदेव उच्यते। तर्हि पदानां व्युत्पत्तिसमयावधृतम् एकविशिष्टार्थबोधतात्पर्यं विरुध्येत। तत्र इदं दृष्टमासीत् विशिष्टार्थबोधतत्त्वं, तत्तु इदानीं न जायते सामान्यरूपेण एकस्यैव आनयनस्य वा गौः वा इति, नाम इति कृत्वा पञ्चम्यन्ततया गृह्णीमः इति कृत्वा किं कल्प्यते,
सामान्य रूपस्य वाच्यस्य अनुपपत्तेः सामान्य रूपं यत् वाच्यम् अर्थात् आनयनम् नयतेः अर्थः आनयन इति पदस्य अर्थः इति यद् वर्तते तस्य सामान्य रूपस्य वाच्यस्य अनुपपत्तेः इदानीम् अनुपपत्तिः जायते अन्योन्यान्वय रूपे विशेषे एव पदार्थाः पर्यवस्यन्ति एवं च ते किं कुर्वन्ति अनुपपत्या संबंधा तेषां यः वर्तते विशेष संबंधा विशेष रूपे अर्थे यः वर्तते संबंधा तादृश संबंधं बोधयति विशिष्टतया स्वं बोधयति इत्यर्थः ततश्च तदुत्तरं कीदृश बोधा जायते इत्युक्तौ गौः इयम् आनीयमानैव आनयनञ्च गोसम्बद्धमेव इति परस्परान्वयलाभात् गवानयन रूप वाक्यार्थ सिद्धि वाक्यार्थस्य स्वरूपमेवमेव वर्तते गोकर्मकम् आनयनमिदं तर्हि तत् कथम् अवबुद्धं पदार्थद्वारा अवबुद्धं पदैः पदार्थस्मरणं कारितम् अथवा पदार्थोपस्थितिः कारिता इयं पदार्थोपस्थितिः अत्र ये पदार्थाः सन्ति ते सामान्यरूपाः वाच्यतया अन्वय तेषाम् अनुपपन्नता वर्तते अतः ते विशेषम् अर्थं बोधे तत्र च शाब्दत्वसिद्ध्यर्थं लक्षणाव्यापारः वक्तव्यः लक्षणा तु सम्बन्धः तेषां वर्तते एव विशेषसम्बन्धः अतः विशेषेण सह सम्बन्धः वर्तते इतरपदार्थेन सह अत्र कर्मत्वादिना यत् सम्बन्धो वर्तते पदार्थेन सह तादृशसम्बन्धेन इव अत्र तेषां बोधः भवति एवञ्च तस्य जनकं पदार्थाः एव गवानयनरूपवाक्यार्थसिद्धिः इदं किं जातम् एतावता पदार्थाः प्रथमतः पश्चात् तेषाम् अन्वयबोधः पदैः पदार्थाः अभिधीयन्ते अभिहितैः पदार्थैः तेषां परस्परं यः सम्बन्धः अन्वयः च वाक्यार्थपदेन उच्यते तस्य बोधः जायते इदानीं तस्य निगमनं कुर्वन्ति श्लोके तेनात्र तेनात्र पदावगताः पुनः पदार्थाः मिथोन्वयं यान् इत्येवम् अभिहितान्वयसिद्धान्तो दर्शितो अस्मदादिना इतः परम् आरम्भः कृतः अन्विताविधान अभिहितान्वयवादयोः तत्र एतत् ग्रन्थसिद्धान्तरीत्या अभिहितान्वयवादः पुरस्क्रियते सिद्धान्ततया अन्विताभिधानवादश्च खण्ड्यते तर्हि अभिहितान्वयवादः किं तात्पर्यं तत्र अभिहितैः पदार्थैः जन्यमानः अन्वयबोधः यस्मिन् मते सः अभिहितान्वयवादः अभिहितैः पदार्थैः यत्र अन्वयस्य बोधः भवति सः अभिहितान्वयवादः द्वितीयं मतं वर्तते प्राभाकरमतं तत्तु इदानीम् इतः अग्रे प्रस्तूयते तेनात्र पदावगताः पुनः पदार्थाः पदावगताः आदौ पदार्थस्मरणं पुनः पदार्थः पुनः इत्यनेन व्यापारान्तरं सूच्यते पदार्थाः मिथोन्वयं यान्ति सामान्यरूपे अनुपपत्त्या वाक्यार्थविशेषे तात्पर्यावसानार्थं मिथः परस्परम् अन्वयं प्राप्नुवन्ति इत्येवम् अभिहितान्वयसिद्धान्तो अभिहितैः पदार्थैः अन्वयबोधः इति सिद्धान्तः दर्शितः अस्मदादीनां भट्टसम्मतः अयम् इतः परं वर्तते अन्विताभिधानस्य विचारः ते किं वदन्ति सकलपदान्तरपूर्तौ इतरपदार्थैः समन्वितं स्वार्थं सर्वपदानि वदन्ति इति अन्येषाम् अन्विताभिधानम् सकलपदान्तरपूर्तौ वाक्यश्रवणोत्तरम् इत्यर्थः उपस्थितिः सर्वाणि वाक्यस्थानि सर्वाणि पदानि उच्चरितानि तदुत्तरम् इतरपदार्थैः समन्वितं स्वार्थं सर्वैः युगपत् पदार्थोपस्थितिः जायते कलेगपोतन्यायेन सर्वपदानि वदन्ति किं वदन्ति इतरपदार्थैः समन्वितं स्वार्थं वदन्ति इतरान्विते शक्तिः इति तेषां मतं वर्तते कारकवाचकशब्दानां नाम कारकपदानां क्रियान्विते क्रियान्वितानां
एवं रीत्या कारक समन्विते अर्थे अतः इतरान्विते इति सामान्यतः उच्यते इतरान्विते शक्ति अतः तदनुसारमेव अत्र वाक्यार्थबोधेऽपि तैः इदमेव उक्तम् अन्विताः एव पदार्थाः अभिधीयन्ते अतएव अन्विताभिधानम् अन्वितानाम् अभिधानम् अतः तैः तादृशैव शाब्दबोधः शाब्दबोधेऽपि परस्परान्वयः एव विषयो मुख्यतया संसर्गः एव तत्र बोध्यते तर्हि सः संसर्गः अत्र वाच्यः वर्तते इति अन्विताभिधानमते विशेषः प्राभाकरमते विशेषः सकल अतः एव सकलपदार्थान्तर सकलपदान्तरपूर्वतौ इतरपदार्थैः समन्वितं स्वार्थम् इतरपदार्थैः समन्वितं स्वार्थं सर्वपदानि वाक्यस्थानि वदन्ति इति अन्येषां प्राभाकराणाम् अन्विताभिधानमतम् इदानीं तस्य विस्तारः वर्तते अग्रे पश्यामः गाम आनय इति प्रथमश्रवणे ही ते पुनः व्युत्पत्ति काले गच्छन्ति तत्र च कथं कार्यान्विते एव शक्तिः भवति इति अत्र विवर्यते गाम आनय इति प्रथमश्रवणे ही गवानयन रूपस्य अन्वितस्य अर्थस्य शब्दः एव बोधकतया ज्ञातः भवता इदानीम् एका अन्या प्रक्रिया उक्ता पदार्थाः अन्वयबोधं जनयन्ति इति परन्तु प्राग्गच्छतु तत्र किं कृतमासीत् गामानय इति एकं वाक्यमुच्चारितं पिण्डितः एव शब्दः पिण्डितस्यैव अर्थस्य बोधकः इति उक्तं तर्हि गामानय इति प्रथमश्रवणे गवानयनरूपस्य अन्वितस्य अर्थस्य न गौः अभिधीयते न च आनयनम् अभिधीयते गवानयनम् अभिधीयते स्म तथैव दृष्टम् अतः गवानयनरूपस्य पिण्डितस्य अन्वितस्य अर्थस्य अन्वितस्य अर्थस्य शब्दः एव बोधकतया ज्ञातः तस्य बोधः केन जातः शब्दः तत्र कार्यकारणभावोऽपि भवतः अन्वयव्यतिरेकाभ्यां सूचितः तर्हि अस्ति शब्दश्रवणोत्तरम् एतादृशपिण्डितार्थबोधः शब्दश्च तत्र समग्रोऽपि वर्तते वाक्यरूपः वाच्यं न तु पदार्थानां तत्र न पदार्थानां व्यापारः मध्ये अवगम्यते सत्यमेव वर्तते तदुत्तरप्रक्रियापि तैः स्वीक्रियते अतः तदनुसारेण पुनरपि पदानाम् एव अन्वितार्थबोधकत्वं वाच्यं बोधकतया ज्ञातः ततः तदनुसारेण पुनरपि पदानाम् एव अन्वितार्थबोधकत्वं वाच्यं न तु पदार्थानां कालान्तरे प्रथमव्युत्पत्तिकाले यद्दृष्टं तदनुसारं पश्चादपि इदम् अङ्गीकर्तव्यं यत् पदानामेव अन्वितार्थबोधकत्वं न तु पदार्थानाम् आवापोद्वापाभ्यां हि पदार्थेषु विविच्यमानेषु अपि तत्र तत्र तैः तैः अन्विताः एव पदार्थाः दृष्टाः न तु एकाकिनः पश्चात् आवापोद्वापः यः भवद्भिः प्रदर्शितः तत्रापि का स्थितिः वर्तते यद्यपि तत्र एवं विवेकः भवति नाम गोपदस्य अर्थः पृथग् वर्तते आनयनपदात् गोपदञ्च पृथग् वाचकं वर्तते आनयनपदमपि तथैव परन्तु तावता न एकाकी अर्थः तत्र उपस्थितो भवति अपि तु इतरान्वितः एव दृश्यते सर्वत्र गोपदम् आनयनान्वितमेव दृष्टः नाम गोपदार्थः आनयनान्वितः एव दृष्टः आनयनामपि गवानयनमेव दृष्टं वर्तते अतः सर्वत्र इतरान्वितस्यैव दर्शनं जातम् इतरान्वितस्यैव बोधः वर्तते तेषाम् अवान्तरभेदः भवतु नाम न तु एकाकिनः इति अन्विते स्वार्थे पदानां शक्तिः न परित्यज्यते गौरवात् अन्यत्र विवेकवशाच्च किं स्वीकृतमासीत् पश्चात् त्यज्यते सा शक्तिः आनयनान्विते इति परन्तु एते कथयन्ति स न त्यज्यते आनयनान्विते नाम इतरान्विते एव शक्तिः भवति तत्र त्यागस्य किञ्चित् प्रमाणं प्रबलतरं न पश्यन्ति ते तर्हि अत्र मध्ये शङ्का केवलपदार्थबोधः एव न जायते वा सर्वत्र यदि इतरान्विते एव शक्तिः तर्हि इतरान्विते एव यादृशे शक्तिः तादृशस्यैव स्मरणं खलु तर्हि पदार्थबोधः एव नास्ति वा एकस्य भूपदस्य अर्थो वा अनेन पदस्य अर्थो वा नैव अस्ति वा इत्युक्तौ वर्तते अवान्तरं ननु किं केवलपदार्थबोधः पदेभ्यो नास्त्येव
नैव भवति वा अस्ति इति ब्रूमः परन्तु कीदृशम् अस्ति कथं प्रदर्शयन्ति पदानि तावत् पृथक् पदार्थान् स्मारयन्ति एव पदानि पृथक् पदार्थस्य स्मरणं जनयन्ति अनुभवात्मक नाम प्रमात्मक अनुभवं न जनयन्ति पदानि एकस्य अर्थस्य पृथक् बोधः जायते पदार्थस्य परन्तु सा न प्रमा इदानीं यदपेक्षितं वर्तते शाब्दबोधरूपं तत्तु कीदृशम् अपेक्षितं वर्तते इतरान्विततया इव तस्यैव शाब्दबोधत्वं वर्तते क्रियाकारकसम्बन्धः सः सर्वोऽपि वाक्यार्थे ज्ञातव्यः तर्हि तस्य एतेषां न जनकत्वं पदानि तस्य जनकानि न इदानीं मध्ये पदार्थस्मरणम् अपि च यद्भवति सः न वाक्यार्थः अतः एकस्य स्मरणं भवतु नाम पदानि तावत् पृथक् पदार्थान् स्मारयन्ति मध्ये न तु तावता विरमन्ति विशेषः कः एतावतैव पदार्थानां व्यापारविरमो नास्ति इदं पूर्वमपि अस्माभिर्दृष्टं यत् तेषां व्युत्पत्तिसमये अवधृतं यद्वर्तते एकविशिष्टार्थबोधजनकत्वं तस्यैव एते पुरस्कारं कुर्वन्ति न तु तावता तद्विरमन्ति विरमति नाम पदम् उच्चारितम् अथवा सर्वाण्यपि वाक्यस्थपदानि तेषाम् इदानीं व्यापारविरमो अस्ति कार्यं तेषां न सम्पन्नमस्ति स्मारितमेव तु स्वं स्वम् अर्थं पुनः इतरपदार्थान्वितत्वेन अभिधायैव विरमन्ति इति राग्धान्तः विशेषः कः पूर्वमते अभिहितान्वयवादे पदार्थस्मरणोत्तरं पदार्थव्यापारेण वाक्यार्थबोधः जायते स्म एते तु वाक्यार्थे शक्तिमेव स्वीकुरु यः अन्वयबोधः इदानीं जायमानः वर्तते सः अन्वयबोधः न लक्षणया जातः तत्रापि शक्तिः एव वर्तते अतः केवलस्य पदार्थस्य अपि मध्ये स्मरणं स्यात् नाम परन्तु न तावत् तत्र विरामः अपि तु इतरपदेन उपस्थितो यः अर्थः तादृश अर्थे अर्थसम्बन्धिनम् अर्थ अन्वितम् एव स्वार्थम् इमानि पदानि वदन्ति सर्वाण्यपि गोपदम् आनयनान्वितं गां वदति एवम् आनयनपदमपि गोकर्मकमेव आनयनं वदति अन्ततो गत्वा अयमेव च वाक्यार्थः वर्तते तर्हि वाक्यार्थस्य बोधः पदैरेव जायते शक्त्या इत्यर्थः फलति अत्र स्मारितमेव तु स्वं स्वम् अर्थं पुनः पृथक् स्मरणं भवतु नाम तदुत्तरप्रक्रिया का पुनः इतरपदार्थान्वितत्वेन अभिधाय आनयनं गोकर्मकमेव एवं गौः आनयनान्वितैव एतादृशबोधः अभिधायैव विरमन्ति इति राग्धान्तः अत्र सामान्यतः एका शङ्का भवितुम् अर्हति यदि गोपदम् आनयनान्वित गोः वाचकं गोत्वस्य एवमेव आनयनपदमपि गोकर्मक आनयनवाचकम् अस्ति तर्हि द्विवारं पदार्थोपस्थित द्विवारं तेषां बोधः भवति वा इति सामान्यतः अस्माकं प्रक्रियावशात् भ्रमः भवति परन्तु तत्रापि ते खलेदपोतन्यायं स्वीकुर्वन्ति अतः निष्कृष्टशक्तिः कुत्र इतरान्विते इतरत् किम् अस्ति इत्युक्तौ तस्मिन् वाक्ये यत् क्रियात्वेन इतरत् श्रुतं तस्य सम्बन्धः सर्वस्यापि सर्वैः कारकैः भवति क्रिया तस्याः क्रियायाः एवं क्रियापदं यत् श्रुतं वर्तते तत्रापि इतरत् विशिष्टं विशेषणीभूतं यद् इतरत् वर्तते तत् किम् इतरत् भवति इत्युक्तौ सन्निधानं यस्य वर्तते अस्मिन् वाक्ये यत् पदमुच्चारितं वर्तते तादृशपदेन यः अर्थः अत्र उपस्थापितो वर्तते तादृश अर्थान्विते एव वाचकत्वं तस्य अतः इतरान्विते शक्तिः इति सामान्यतः इतरत् किं भवति इति तत्तद् वाक्ये समभिव्याहारवशात् सः अर्थः उपस्थितो भवति एवञ्च सर्वाण्यपि पदानि एकस्मिन्नेव काले आकाङ्क्षायोग्यतासन्निधिवशाद् एकत्र आगतानि एकं विशिष्टम् अर्थं वदन्ति परन्तु एकः कश्चन एकं किञ्चित् पदम् एकस्य एव कस्यचित् अर्थस्य वाचकं न भवति अपि तु कारकपदानि क्रियासंयुक्तानि क्रिया अन्वितस्यैव अर्थस्य वाचकानि क्रियापदञ्च तत्र वाक्ये यत् कारकाणि यानि कारकाणि सन्ति तदन्वितस्यैव वाचकानि द्विरुक्तिः द्विः उपस्थितिः वा इत्यादिकं तन्मते न भवति
कलेगपोतन न्यायः तत्र अंगीक्रियते वाक् उपस्थिति शक्त्या पदार्थोपस्थिति वाक्यार्थोपस्थिति विषयेपि तैः किं जातम् अन्ततो गत्वा तस्य निगमनम् इदानीं तैः क्रियते अतः पदाभिधेयः एव अन्वित रूपो वाक्यार्थः न तु पदार्थगम्यः पदार्थ वाक्यार्थः कीदृशः वर्तते पद अभिधेयः अभिधेयः एव वाक्यार्थः संसर्गांशे शक्ति स्वीकारेण इदमेव फलति यद् वाक्यार्थः अभिधा विषयीभूतो भवति शक्त्या एव उपस्थीयते उपस्थाप्यते पदैरेव उपस्थाप्यते पदार्थस्य व्यापारः एव नास्ति मध्ये वाक्यार्थः न तु पदार्थगम्यः पदार्थगम्यः कुतो नास्ति इदानीम् इदमपि तैः वक्तव्यं तदुच्यते बाधकं किञ्चित् वक्तव्यम् अतः तद् बाधकमुच्यते पदार्थगम्यत्वे च भवदुक्तरीत्या यदि पदार्थाः उपस्थिताः पदार्थं वाक्यार्थबोधं जनयन्ति तर्हि का स्थितिः भवेत् पदार्थगम्यत्वे च प्रमाणान्तरप्रतिपन्नानामपि पदार्थानाम् अन्वयः स्यात् न च असौ दृश्यते यः गाम् आनय इति वाक्येन बोधो जातः तस्मिन् बोधे कर्मत्वेन अन्विता गौः आनयनं च क्रियाभूतं दृश्यते तत्र आनयनं भवता उच्यते पदार्थैः वाक्यार्थस्य बोधः जायते यौ च द्वौ अर्थौ अस्मिन् वाक्ये अस्मिन् वाक्यार्थे बुध्यमानौ वर्तेते तौ यदि पदार्थबोधद्वारा परस्परं संयोग सम्बन्धं ज्ञात्वा यदि तेषां बोधः भवति तर्हि चक्षुरिन्द्रियेण इदानीम् अश्वः समीपमेव वर्तते चक्षुरिन्द्रियेण वाक्यश्रोता अश्वमपि पश्यति अश्वस्यापि उपस्थितिः इदानीं जाता ज्ञानं तस्यापि जायमानं वर्तते तर्हि किं भो तर्हि पदार्थः उपस्थितः कश्चन सः पदार्थः अन्वयबोधकः इति भवता वक्तव्यम् तर्हि उपस्थितः पदार्थः प्रमाणान्तरेण उपस्थितः पदार्थोऽपि शाब्दबोधविषयी भूतो भविष्यति वाक्यश्रवणकाले अतः पदार्थाः यदि बोधको इति उच्यते चेत् अयं दोषः भवति पदमेव बोधकमिति उच्यते चेत् अयं दोषः न भवति अतः पदार्थस्य व्यापारः तेन स्वीकर्तव्यः प्रमाणान्तरप्रतिपन्नानाम् अपि पदार्थानाम् अन्वयः स्यात् अन्वयबोधः स्यात् इति कृत्वा न च असौ दृश्यते एवञ्च न दृश्यते यत् श्रुतं तन्मात्रविषयकः बोधः अथवा शाब्दबोधे यद्भास्य भासते तस्य पदोपस्थाप्यत्वमेव वर्तते अतः अतिरिक्तस्य अर्थस्य प्रवेशाय अवकाशो नास्ति पदार्थः यदि बोधकः इति उच्यते चेत् उपस्थितः पदार्थः स्व अन्वयमपि बोधयेत् इति कृत्वा वारयितुं न शक्यते बाधकं किञ्चित् तत्र नास्ति इति कृत्वा तस्यापि शाब्दबोधे भानं स्यात् एवञ्च वाक्यार्थः वाच्यार्थः वाच्यः वर्तते शक्ति बोध्यः वर्तते इति कृत्वा अन्विताभिधानम् इदम् उपसंवृते संह्रियते अत्र अन्वितस्य अभिधानम् अन्वितस्य अन्वययुक्तस्यैव अर्थस्य इतरान्वितस्यैव अर्थस्य अभिधानम् एतेनैव वाक्यार्थेऽपि शक्तिः वर्तते इत्यर्थः फलति इदं वर्तते अन्विताभिधान मतम् इतः परमस्य पुनः निरसनं कृत्वा अग्रे गम्यते अत्र यदि किञ्चित् प्रष्टव्यमस्ति चेत् तथा कुर्मः आमाचार्य यदि प्रश्नाः सन्ति तर्हि पृच्छन्तु आचार्य अत्र पदार्थाः लक्षणया एव वाक्यार्थं बोधयन्ति इति ग्रन्थपङ्क्तिः वर्तते लक्षणा एव गङ्गायां मीनाः इति वाक्ये तु वयं गङ्गायां मीनाः इत्यत्र अनुपपत्तिः नास्ति एव किल एवम् आचार्य अत्र सिद्धान्तः कृतः लक्षणया एव सर्वदा शाब्दबोधो भवति इति परन्तु गङ्गायां मीनाः इत्यत्र तु नास्ति खलु तथा अपेक्षा इति प्रश्नः ओहो हा अत्र इदम् अस्माभिः ज्ञातव्यं
गंगायां नाम लक्षणया वाक्यार्थबोधः भवति इत्यस्य तात्पर्यं पदानां तत्र लक्षणावृत्त्या पदार्थ उपस्थितिः इत्यर्थो न पदानि तु शक्त्यैव अर्थम् उपस्थापयन्ति अर्थाः यदा पदार्थाः यदा पदार्थ वाक्यार्थं बोधयन्ति तस्मिन् काले कया वृत्त्या अन्यथा बोध्यमानः वाक्यार्थः शब्दो न स्यात् अतः शब्दबोधे तस्य अन्वयस्य भानार्थं पदार्थाः तत्र लक्षणया बोधयन्ति एवञ्च पदार्थवृत्तिः सा लक्षणा न पदवृत्तिः गंगायां घोषः इत्यत्रापि लक्षणा पदार्थवृत्तिरेव भवति संयोगसम्बन्धः तत्र बुध्यते प्रवाहतीरयोः अतः तत्रापि पदार्थवृत्तिरेव लक्षणा भवति परन्तु पदार्थोपस्थितौ सा नैव उपयुज्यते अत्र या वाक्यार्थबोधस्य कृते या पदार्थानां लक्षणा सा पदार्थोपस्थितौ न पदार्थोपस्थितौ शक्तिव्यापारः एव वाक्यार्थज्ञानार्थं पदार्थाः लक्षणया वाक्यार्थं बोधयन्ति इति अन्यो अंशः द्वितीयव्यापारः गंगायां मीनः इति उच्यते चेत् अत्र शक्त्या एव सर्वेपि पदार्थाः उपस्थिताः तत्र मीनाः मीनपदेन उपस्थिताः गंगा तु नाम प्रवाहः गंगापदेन उपस्थितः शक्तिवृत्त्या एव शक्त्या एव उपस्थितिः द्वयोः इतः परं मीनेषु यद् गंगाधिकरणत्वं ज्ञायते अयं यः सम्बन्धः ज्ञायते अन्वयभूतः तादृश अन्वयबोधस्तु मीमांसामते अत्रापि लक्षणया एव मीनाः गंगा च विशेषे पर्यवसानार्थं स्व विशेषे पर्यवसानार्थं लक्षणया अन्वयं बोधयति आमचर्य इदानीं स्पष्टं वा एवमचर्य मञ्च पदार्थोपस्थितिविषये तु शक्तिः एव वाक्यार्थज्ञानार्थं लक्षणं प्रश्नाः सन्ति वा प्रश्नाः सन्ति चेत् प्रष्टुं शक्नुमः अन्यथा पश्चात् ग्रूप् मध्येपि स्थापयितुं शक्यन्ते प्रश्नाः तेषाम् उत्तरं श्वः प्रदीयते तर्हि किञ्चित् पठनीयं वा इदानीं निमेषचतुष्टयम् अवशिष्टं किञ्चित् पङ्क्तिं न वदामि किञ्चित् अत्र ये विशेषाः अस्माभिः ध्यातव्याः सन्ति तान् वदामि अत्र प्रायः अस्माभिः एतावत्पर्यन्तं तर्कसङ्ग्रहग्रन्थाधारेण नाम न्यायग्रन्थाधारेणैव चिन्तनं दृष्टमिति प्रायः अवगत्य मया उच्यते अत्र विशिष्य मीमांसादर्शने पदस्य स्वरूपं किम् शब्दस्य द्रव्यत्वमस्ति वा गुणत्वं प्रायः अस्माभिः ज्ञायते शब्दः शब्दगुणकम् आकाशम् इत्यनुसारं शब्दः आकाशगुणः अस्ति सः विषयः के के विषयाः अत्र शाब्दबोधे प्रक्रियायां नूतनाः भवन्ति इत्युक्तौ शब्दः गुणो न भवति शब्दः एकं द्रव्यं वर्तते शब्दः विभुद्रव्यं वर्तते शब्दः नित्यं द्रव्यं वर्तते अनन्तरं पदस्य स्वरूपमपि अस्माभिः एतावत् अवबुद्धमस्ति द्विविधम् अस्माभिर्ज्ञायते शक्तं पदं सुप्तिङन्तं पदमिति तत्र शक्तं पदमिति तु अस्ति एव अर्थः परन्तु पदं नाम अतिरिक्तं किञ्चित् वर्णेभ्यः अतिरिक्तं किञ्चित् अवयविभूतम् अतिरिक्तः कश्चन पदार्थः अस्माभिः प्रतीयते यथा गौ इत्यत्र गकारोत्तरवर्ति ओकारोत्तरवर्ति इति वर्णानाम् अनुक्रमण्या भिन्नः कश्चन अतिरिक्तः अवयवी अस्माभिः एतावत्पर्यन्तम् अवगम्यते मीमांसायां तु वर्णपदवादः वर्तते नाम वर्णानामेव नित्यानां वर्णानाम् एव पदरूपत्वम् अत्र अस्ति पदमिति अतिरिक्तं नास्त्येव किञ्चित् वर्णाः एव वाचकाः अर्थस्य तत्र क्रमविशिष्टा आनुपूर्वी विशिष्टाः वर्णाः स्मृताः सन्तः अर्थस्य बोधकाः भवन्ति इत्येवमपि एकः अंशः अस्माभिः मीमांसायां ज्ञातव्यः वाक्यार्थबोधे शब्दसम्बन्धी एव भवति अयं शक्तेः स्वरूपमपि अत्र भिन्नमेव वर्तते इच्छा सङ्केतो वा नाम अस्मात् पदाद् अयमर्थो बोद्धव्या इति ईश्वरसङ्केतो वा केवलसङ्केतो वा शक्तिः इति तर्कमतम् अस्माभिः दृष्टमस्ति अत्र तु तथा नास्ति अत्र तु
पदपदार्थ संबंध कः अस्ति इत्युक्तौ प्रत्याय प्रत्यायक लक्षणः पदपदार्थ संबंधः अत्र भवति। पदं प्रत्यायकं पदार्थाः प्रत्यायाः प्रत्यय विषयीभूताः। अतः इदं प्रत्यायकत्वं नाम किम्? अन्ततो गत्वा कार्यानुकूलया शक्तिः भवति। शक्तिः यः एकः गुणः अत्र स्वीक्रियते तादृश शक्तिरूप अतिरिक्त पदार्थो यः अस्माभिः तत्र अन्यत्र वादेषु दृष्टः सः अतिरिक्त पदार्थ एव अत्र शक्तिस्वरूपः पदनिष्ठः अर्थप्रत्यायकः वर्तते। अतः इच्छारूपशक्तिः अत्र नास्ति। इदमपि अस्माभिः ज्ञातव्यम्। एवञ्च वर्णाः इदानीम् अन्योपि एकः कः विषयः अवधेयः अस्ति अत्र? ध्वनयः, ध्वनिः इति। ध्वन्यात्मको वर्णात्मकश्च शब्दो इति अस्माभिर्पूर्वं दृष्टं खलु। अत्र तथा नास्ति। अत्र ध्वनिः वायुद्रव्यस्य एकः गुणः। तस्य किं कार्यं वर्तते इत्युक्तौ ध्वनिः शब्दम् अभिव्यञ्जयति। शब्दः विभु नित्यं द्रव्यं वर्तते, तस्य अभिव्यक्तिः भवति ध्वन्या। एवञ्च ध्वनिः यः कण्ठताल्वादितो निर्गतः वायुः सः तद्वृत्तियो ध्वन्यात्मक ध्वनिगुणः सः गुणः शब्दम् अभिव्यञ्जयति। अनुक्रमविशिष्टान् गकारादिवर्णान् अभिव्यञ्जयति। ते च वर्णाः गोरूपम् अर्थम् उपस्थाप अभिव्यक्तास्सन्तः। अत्र इतोपि अन्ये केचन रोचकाः विषयाः सन्ति, यदि अस्माकं समयः लभ्यते कदाचित् कक्षायां चेत् कुर्मः। अत्र स्थापयामि। आचार्य मतपाथोधु बालानपि निनीशतां धीमतां कोऽपि गोपालो न कोपयुवास्तः।